गणपतेः आरात्रिकम्। रिद्धिसिद्ध्याधिपतिस्त्वं हे गौरीसुत। एकविंशतिः प्रियगणना ते अस्ति एकदन्त। जयतु जयतु गणराजः वन्दे श्रीगणेशं। स्वीकृत्य रात्रिकं नित्यं देहि दर्शनम्। मूलाधारे करोषि त्वं कुण्डलिनीं जागृतं। भक्ताः अनुगृह्णन्ति उदित्वा गम्भीरमन्त्रं। तिलकेन स्थापितः गणेशोत्सवोऽयं। तेन भवति राष्ट्रिय एकात्मतेयं। जयतु जयतु गणराजः वन्दे श्रीगणेशं। स्वीकृत्य रात्रिकं नित्यं देहि दर्शनम्। आनन्दस्य दाता मङ्गलदायकस्त्वं। शिरे दुर्वाः प्रस्थाप्य शाम्यसि चित्तं। ते चरणे स्पृष्ट्वा लभते सद्बुद्धिं। लड्डूकनैवेद्यं समर्प्य भवत्येच्छापूर्तिं। जयतु जयतु गणराजः वन्दे श्रीगणेशं। स्वीकृत्य रात्रिकं नित्यं देहि दर्शनम्। रिद्धिसिद्ध्याधिपतिस्त्वं हे गौरीसुत। एकविंशतिः प्रियगणना ते अस्ति एकदन्त। जयतु जयतु गणराजः वन्दे श्रीगणेशं। स्वीकृत्य रात्रिकं नित्यं देहि दर्शनम्।